अथ सप्तमोऽध्यायः व्यास उवाच दत्ते ग्रहे तु राजेन्द्र वासवः कुपितो भृशं प्रोवाच च वनं तत्र दर्शयन् बलमात्मनः मा ब्रह्मबन्धो मर्यादा इमां त्वं कर्तुमर्हसि वदिष्यामि द्विषन्तं त्वां विश्वरूपमिवापरम् चवन उवाच मावमंस्था महात्मानोरूपद्रवेण वर्चसा यौ चक्रतुर्मां मघवन् बृन्दारकमिवापरम् ऋते त्वां विबुधाश्चान्ये कथं वा दधते गृहम् अश्विनावपि देवेन्द्र देवौ विद्धि परन्तपौ इन्द्र उवाच भिषजौ नार्हतः कामं गृहं यज्ञे कथञ्चन यदि दित्ससि मन्दात्मन् शिरच्छेत्स्यामि साम्प्रतं व्यास उवाच अनादृत्य तु तद्वाक्यं वासवस्य च भार्गवः ग्रहं तु ग्राहयामास भर्त्स्यन्निव तं मृषम् सोमपात्रं यदा ताभ्यां गृहीतं तु पिपासया समीक्ष्य बलभिद्धेव इदं वचनमब्रवीत् आभ्यामर्थाय सोमं त्वं ग्राहयिष्यसि चेत् स्वयं वज्रं तु प्रहरिष्यामि विश्वरूपमिवापरम् वासवेनैव मुक्तस्तु भार्गवश्चातिगर्वितः जग्राहविधिवत् सोममश्वेभ्यामतिमन्युमान् इन्द्रोऽपि प्राक्षिपत्कोपाद्वज्रा वज्रमस्मै स्वमायुधम् पश्यतां सर्वदेवानां सूर्यकोटिसमप्रभं प्रेरितं चाशनिं प्रेक्ष्य च वनस्तपसा ततः स्तम्भयामास वज्रं स शक्रस्यामित तेजसः कृत्यया स महाबाहुरिन्द्रं हन्तुमिहोद्यतः जुहावाग्नो श्रुतं हव्यं मन्त्रेण मुनिसत्तमः तत्र कृत्य समुत्पन्ना च वनस्य तपोबलात् प्रबलपुरुषक्रूरो बृहत्कायो महासुरः मदो नाम महाघोरो भयदप्राणिनामिह शरीरे पर्वताकारस्तीक्ष्णदंष्ट्रो भयानकः चतस्रश्चायतादंष्ट्रो योजनानां शतं शतम् इतरे त्वस्य दशना बभूवोर्दशयोजनाः बाहूपर्वतसङ्काशा वायतौ क्रूरदर्शनौ जिह्वातो भीषणा क्रूरा लेलिहानानभस्तलं ग्रीवातु गिरिशृङ्गाभा कठिना भीषणा भृशम् नखव्याघ्रनखप्रख्याः केशाश्चातीव भीषणाः शरीरं कञ्जलाभं च तस्य चास्यं भयानकं नेत्रे दावानलप्रख्ये भीषणेति भयानके
हनोरेका स्थिता तस्य भूमा वेका दिवं गता एवं विदत् समुत्पन्नो मदो नाम बृहत्तनुः तं विलोक्य सुरा सर्वे भयमाजग्मुरं हसा इन्द्रोऽपि भयसन्त्रस्तो युद्धाय न मनो दधे दैत्योऽपि वदने कामं वज्रमादाय संस्थितः व्याप्तं नभो घोरदृष्टिर्ग्रसन्निव जगत्त्रयं स भक्षयिष्यन् संक्रुद्धः शतक्रतोमुपाद्रवत् चक्रुषुश्च सुरा सर्वे हाहतास्मेति संस्थिताः इन्द्रस्तम्भितबाहुस्तु मुमुक्षोर्वज्रमन्तिकात् न शशाकपविं तस्मिन् प्रहर्तुं पाकशासनः वज्रहस्तसुरेशानस्तं वीक्ष्य कालसन्निभम् सस्मारमनसा तत्र गुरुं समय कोविदं स्मरणादाजगामाशु बृहस्पतिरुदारधीः गुरुस्तत्समयं दृष्ट्वा विपत्तिसदृशं महत् विचार्य मनसा कृत्यं तमुवाच शचीपतिम् दुःसाध्योऽयं महामन्त्रैर्त्वयं वज्रेण वासव असुरो मदसंज्ञस्तु यज्ञकुण्डात् समुत्थितः तपोबलमृषे सम्यक् च वनस्य महाबलः अनिवार्यो ह्यहं शत्रुस्त्वया देवैस्तथा मया शरणं याहि देवेश च्यवनस्य महात्मनः सन्निवारयिता नूनं कृत्यामात्मकृतां किल न निवारयितुं शक्ता शक्तिभक्तरुषं क्वचित् व्यासोवाच इत्युक्तो गुरुणा शक्रस्तदा गच्छन् मुनिं प्रति प्रणम्य शिरसा नम्रस्तमुवाच भयान्वितः शमस्व मुनिशार्दूल शमयासुरमुद्यतं प्रसन्नो भव सर्वज्ञ वचनं ते करोम्यहम्।